इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारतस्य युद्धम् आतङ्केन आतङ्कवादिभिः सह अस्ति, न तु पाकिस्तान सैन्येन सह इति बोधितवान् वायुसञ्चालनमहानिदेशकः एयर मार्शल ए.के. भारती। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्याः निजावासे एकस्य उच्चस्तरीयोपवेशनस्य अध्यक्षता कृता। प्रधानमन्त्री नरेन्द्रमोदी अद्य 8 राष्ट्रं सम्बोधयिष्यति। भारत-पाकिस्तानयोः युद्धविरामानन्तरं तत्कालप्रभावेण अद्यारभ्य नागरिकविमानानां परिचालनाय पिहितानि 32 विमानस्थानकानि पुनरुद्घाटितानि सन्ति। यूक्रेनदेशस्य राष्ट्रपतिः वोलोडिमिर ज़ेलेन्स्की इत्यनेन तुर्कीदेशे स्वस्य रूसदेशीयेन समकक्षेण व्लादिमिर पुतिन इत्यनेन सह द्वयोः राष्ट्रयोः मध्ये प्रचलतः संघर्षस्य समाप्त्यर्थं चर्चायाः इच्छा प्रकटिता। विराट कोहली इत्यनेन निकष क्रिकेट क्रीडायाः निवृत्तिः घोषिता। अनेनैव सह श्वेतवर्णीयवस्त्रे 14 वर्षाणां यात्रापि अन्ताराष्ट्रियस्तरे समाप्ता। अपि च अद्य सम्पूर्णे विश्वे बुद्धपूर्णिमोत्सवः पारम्परिकरूपेण समाचर्यते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य सायं 8 राष्ट्रं सम्बोधयिष्यति। श्रीमोदिनः एतत् सम्बोधनं पहलगामक्षेत्रे दुरापादितस्य आतङ्क्याक्रमणानन्तरं भारतेन समारब्धस्य ऑपरेशन सिन्दूराख्यस्य अभियानानन्तरं भविष्यति, यस्मिन् 25 भारतीयाः एकः नेपाली नागरिकश्च आततायिभिः निहतः आसीत्। वायुसञ्चालनमहानिदेशकः एयर मार्शल ए.के. भारती अद्य सबलं प्रतिपादितवान् यत् भारतस्य युद्धम् आतङ्कवादिभिः सह तेषां समर्थनदातुः मूलसंरचनया च सह अस्ति, न तु पाकिस्तान सैन्येन सह। सः अवदत् यत् पाकिस्तान सैन्येन आतङ्कवादीनां कृते हस्तक्षेपं कृत्वा स्वकीयं पक्षं चितम् इति दुःखदं च, येन भारतीय सशस्त्र सैन्यबलानि तादृशीं प्रतिक्रियां प्रदातुं बाध्याः अजायन्। We also iterated that our fight was with terrorists and their support infrastructure and not with Pakistan military. However, it is a pity that the Pakistan military chose to intervene and bat for the terrorists, which compelled us to respond in kind. दोस्तों, हमारी लड़ाई आतंकवाद और आतंकवादियों के खिलाफ थी, इसलिए 7 मई को हमने केवल आतंकवादी ठिकानों पर ही हमला किया था। दिल्ल्यां वार्ताहरान् संसूचयन् एयर मार्शल भारतिना विस्तरेण उक्तं यत् भारतीयसेनाभिः कथं सिन्दूराभियानकाले देशस्य वायुस्थलसेनयोः संयुक्ताभियानेन जलधनयोः क्षतिः न्यूनीकृतेति। डीजीएओ इत्यनेन उक्तं यत् एषा सुदृढा वायुरक्षा एडी इत्याख्या प्रणाली बहुस्तरीया, संवेदिका, वैविध्ययुता, विशाला च अस्ति इति प्रतिपादितम्। हमारी तरफ से हमारी एयर डिफेंस सिस्टम्स देश के लिए दीवार की तरह खड़ी थी और इसको भेदना दुश्मन के लिए नामुमकिन था। This brings me to the point, how have Indian forces managed to minimize the damage to both civilian and military infra in the country in spite of the unrelenting efforts by the Pakistani forces? Most of you and the majority populace within the country have had a lot to say about the layered and integrated air defense systems put in place by the Indian Armed Forces, which includes the assets of the Indian Army, the Indian Navy, in addition to the primary air defense assets of the Indian Air Force. एयर मार्शल भारती भारतस्य युद्धसिद्धाः प्रणाल्यः कालिकपरीक्षायां सिद्धत्वं प्रदर्शितवत्यः इति अवदत्। एयर मार्शल भारती इत्यनेन सूचितं यत् पाकिस्तानेन नियोजितानां ड्रोनाख्यानां मानवरहितयुद्धविमानानां च असङ्ख्यानि तरङ्गाणि स्वदेशीयविकसिताभिः मृदुकठिनावरोधक्षमाभिः यूएस प्रणालीभिश्च सुप्रशिक्षितैः भारतीयवायुरक्षासैनिकैः विफलीकृताः। आकाश सिस्टम इत्यादीनां स्वदेशीयवायुरक्षाव्यवस्थानां चमत्कारकरं प्रदर्शनमपि सः आरेखितवान्।
सः स्वीकृतवान् यत् अत्याधुनिकसाधनानां शस्त्रव्यवस्थानां च अधिग्रहणे भारतसर्वकारस्य अव्यवहितार्थिकसमर्थनेन विगतदशके शक्तिशाली एडी इत्याख्यस्य वातावरणस्य संयोजनं परिचालनं च सम्भवम् अभवदिति गतसप्ताहे शत्रोः प्रतिकारत्वेन प्राप्तानां परिणामानां विषये वदन् एयर मार्शल भारतीः अवदत् यत् अस्माभिः चीनमूलस्य पाकिस्तानस्य PL-15 इति क्षेपणास्त्रं मानवरहितविमानप्रणाली च लक्ष्यीकृत्वा पातितमिति। We have talked about the loiter munitions and the unmanned aerial systems, and here are some of the glimpses of those systems which we have brought down. To your right, with the right undercarriage or the wheel, you can see is the Yeeha system, which is of Chinese origin with Pakistan. You can see some quadcopters and you can see one odd Sonka drone hanging by the wire. All these have been brought down by our trained crew and air defense systems. भारतस्य आक्रमककार्याणां विषये DGAO इत्यनेन भारतीयसेनाभिः नूरखान वायुसेनास्थानके रामयार खान वायुसेनास्थानके च आक्रमणानाम् उल्लेखं कुर्वता प्रतिद्वन्द्वस्य दीर्घतां विस्तारं च कथमासीदित्युक्तम्। सैन्यसञ्चालनस्य महानिदेशकः लेफ्टिनेंट जनरल राजीव घई इत्यनेन उक्तं यत् भारतीय रक्षाव्यवस्था पूर्वस्मादेव सुसज्जा आसीत्। सः अवदत् यत् कदापि पाकिस्तानी वायुसेना मे मासस्य 9-10 दिनाङ्कयोः रात्रौ भारतीयविमानक्षेत्रेषु लक्ष्यं कर्तुं प्रयतति स्म। तदा बहुस्तरीयैः प्रत्युत्तरात्मकैः वायुरक्षाजालादिभिश्च ते निरुद्धाः। भारतस्य वायुरक्षाक्षेत्रे प्रवेशस्य पाकिस्तानस्य सम्भावना नास्ति इति सः अबोधयत्। DGMO VSF इति संस्थायाः कार्येषु सहकार्यस्य च अपि प्रशंसाम् अकरोत्। अगर आप सारे सिस्टम्स को पार कर भी गए तो आपको फिर भी एयरफील्ड या लॉजिस्टिक इंस्टॉलेशन या जो भी चीज को आप टारगेट कर रहे हैं उसमें पहुंचने से पहले कोई ना कोई इस लेयर्ड ग्रिड का सिस्टम जरूर गिरा देगा। जो दुर्दशा कल आपने पाकिस्तान एयरफील्ड्स की देखी, हमारी एयरफील्ड्स हर प्रकार से ऑपरेशनल हैं। यही नहीं, पाकिस्तान के ड्रोन्स और वेपनाइज्ड UAVs से की गई हमलावर कोशिशें भी इस ग्रिड के कारण नाकाम हुई और जो बचे कुचे ड्रोन्स थे उन्हें हमारे शोल्डर फायर्ड हथियारों से मार गिराया गया। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्याः निजावासे एकस्य उच्चस्तरीयोपवेशनस्य अध्यक्षता कृता। उपवेशने रक्षामन्त्री राजनाथ सिंहः, विदेशमन्त्री डॉ एस जयशंकरः, राष्ट्रियसुरक्षापरामर्शदः अजीत डोभालः, सर्वसैन्यप्रमुखः जनरल अनिल चौहानः, त्रयाणां सेनानां प्रमुखाः, अन्ये च वरिष्ठाधिकारिणः अपि सम्मिलिताः अभवन्। भारत पाकिस्तानयोः युद्धविरामानन्तरं तत्कालप्रभावेण अधुना नागरिकविमानानां परिचालनाय पिहितानि 32 विमानस्थानकानि पुनरुद्घाटितानि सन्ति। यूक्रेनदेशस्य राष्ट्रपतिः वोलोडिमिर जेलेन्स्की इत्यनेन तुर्कीदेशे स्वस्य रूसदेशीयेन समकक्षेण व्लादिमिर पुटिन इत्यनेन सह द्वयोः राष्ट्रयोर्मध्ये प्रचलतः संघर्षस्य समाप्त्यर्थं चर्चायाः इच्छा प्रकटिता। अद्य सम्पूर्णे विश्वे बुद्धपूर्णिमोत्सवः पारम्परिकरूपेण समाचर्यते। बोधगयां महाबोधवृक्षस्य अधः बोधावाप्तेः निर्वाणस्य च दिवसत्वेन दिवसोऽयम् आमान्यते। अस्य दिवसस्य स्मरणं सम्पूर्णे विश्वे बौद्धैः हिन्दुभिश्च सश्रद्धया क्रियते। विराट कोहली इत्यनेन निकष क्रिकेट क्रीडायाः निवृत्तिः घोषिता। अनेनैव सह तस्य श्वेतवर्णीयवस्त्रे 14 वर्षाणां यात्रापि अन्ताराष्ट्रियस्तरे समाप्ता। क्रिकेट क्रीडायाः आधुनिकक्रीडकेषु अन्यतमेन विराटेन सामाजिकपटलेषु प्रशंसकैः सह वार्तैषा प्रसारिता। रोहितानन्तरं विराटस्य घोषणया भारतीय निकष क्रिकेट क्रीडायाः एकस्य युगस्य समाप्तिः अभवत्। विराटः क्रीडायाः दीर्घतमे प्रारूपे 23+100 क्रीडासु 46.85 इति प्रतिधावनाङ्काधारेण 300-200 धावनाङ्कान् सह सञ्चितवान्। 14-वर्षीय निकषक्रीडायां विराटः भारताय सचिन तेंदुलकर, राहुल द्रविड़, सुनील गावस्कर इत्येतेषाम् अनन्तरं चतुर्थः सर्वाधिकधावनाङ्कनिर्माता अस्ति इति वार्ताः।